सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जयिन्यं महाकालम् ओंकारं ममलेश्वरं परल्ले वैद्यनाथं च डाकिन्यं भीमाशङ्करं सेतुबन्धे तु रामेशं नागेशं दारुकावने वाराणस्यं तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं घृष्मेशं तु शिवालये। एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठे नरः। सप्तजन्मं कृतपापं स्मरणेन विनश्यति। ॐ नमः शिवाय।